श्री रुद्राध्याय प्रश्न महामंत्रस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणवोर्जस्वरूपोऽयोऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीशाम्ब परमेश्वर प्रसाद सिद्ध्यर्थे श्रीरुद्र जपे विनियोगः अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः चातुर्मास्यात्मने मध्यमाभ्याम् नमः निरोढपशुबन्धात्मने अनामिकाभ्याम् नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वशत् निरोढपशुबन्धात्मने कवचायोऽहम् ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्वात्मने हस्त्राय भट् भूर्भुवस्वरो इति निग्बन्धः ध्यानम् आपातालभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुमान्तावृतैः अस्तोकाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन्ने ध्याये दीप्स्यत सिद्धये ध्रुवपदम् विप्रो विषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभसितहि मरुता भाषमानाभुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः द्रक्षारुद्राक्षमाला प्रकटितविभवाः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवाः न प्रयच्छन्तु सौख्यम् शञ्च मे मघश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौवनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रसोश्च मे शीरम् च मे नजश्च मे ऋतम् च मे वृतम् च मे यक्ष्मम् च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वम् च मे अनमित्रम् च मे भयम् च मे सुगम् च मे सगनम् च मे सूषा च मे सुदिनम् च मे ॐ शान्ति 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 ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभुतो दयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषः शिवतमा शिवम् बभूवते धनुः शिवाशरव्या यातवतया नो रुद्रमृणया याते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिजाकसीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरु माहिगुंसेः पुरुषम् जगत् शिवे न वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगदयक्ष्मगम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषग् अहेकश्च सर्वा अञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणबुधबभ्यः स्वमङ्गलः
ये चेवागम् रुद्र अभितो जक्षुष्यतः सहस्रशो वैशागम् हेडजीमहे असंयो वसर्पथिनीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुतहार्यः उतैनम् विश्वा भूतानि स दृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो रात्रियोर्ज्याम् याश्च ते हस्तयिषभः पराता भगवो वप अवतत्य धनुस्त्वगम् सहस्राक्षसतेषु ते निषेर्य शल्यानाम् मुखा शिवो नः सुमना भव विज्जन्धनः कपर्दिनो विशल्यो वानवागम् हुता अनेशन्नस्येष व आभुरस्य निषङ्गतिः याते हेतिर्मे धृष्टमहस्ते बभूवते धनुः त्वयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् रणक्तु विश्वतः अथो यजिषुधिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्चराय त्रिणीमते पथीनाम् पतये नमो नमो बभ्रुषाय विल्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवेदिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राजा तथा विने क्षेत्राणाम् पतये नमो नमः सूतायाहन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवत्कृतायौषधीनाम् पतये नमो नम उच्चैर्घोषाया क्रन्दयते पत्थीनाम् पतये नमो नमः कृत्स्रभेताय धावते सत्त्वनाम् पतये नमः नमः सहवानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिने स्तेनानाम् पतये नमो नमो निषङ्गिन यषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेलवे परिचलायारण्यानाम् पतये नमो नमः श्रिकाभ्यो इहागुन्धभ्यो वष्णताम् पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानाम् पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम यशुमद्भ्यो धन्वाविभ्यश्च भो नमो नम आतङ्गानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आगच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च भो नमो नम आसीनेभ्यश्च जानेभ्यश्च भो नमो नम
स्वपद्यो जाग्रद्धश्च वो नमो नमस्त्यच्छद्धो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगं हतेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जष्टेभ्यो निषादेभ्यश्च वो नमो नमः यशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयभ्यश्च स्वनेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्ताय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च दिपिभिष्टाय च नमो मेढुट्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो गृहते च वर्षेगसे च नमो वृद्धाय च संवृद्धने च नमो अग्रजाय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रजाय च शेभ्याय च नम ओर्व्याय चावस्वन्याय च नम स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अवगल्भाय च नमो जघन्याय च वज्रजाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः गुर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चासुरथाय च नमः सूराय चाविन्दने च नमो वर्मिणे च वरोधिने च नमो बिल्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो झट्नरे च प्रमृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिपते च नमस्ते श्रेष्ठवेदायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय चामट्याय च नमो वर्ष्याय चामर्ष्याय च नमो वेद्याय च विद्युत्याय च नमः केध्रियाय चातप्याय च नमो वात्याय च रेष्ट्रियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेजेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्
शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेऽर्थ्याय च कौल्याय च नमः पाण्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमश्चष्प्याय च फेण्याय च नमः श्रीगत्याय च प्रभाह्याय च नम हिरण्याय च प्रभत्स्याय च नमः किंशिलाय च क्षयणाय च नमः कवर्तिने च पुलस्तके च नभोगोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमोः सरय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय हरिद्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसत्याय च नमो भगुरमाणाय चाभिघ्नते च नम आर्किलते च प्रखिलते च नमो वक्रिभ्यो देवानागम् हृतगेभ्यो नमो विक्षीणकेभ्यो नमो विजृम्भत्केभ्यो नम आनिर्हतेभ्यो नम आमे भत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नेन लोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभिर्मारोमो येषाम् किञ्च नाम मते याते रुद्रशिवातनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजे जगानाम् ऋणधीमसे इमागुम् रुद्राय तमसे कपर्दिने क्षयद्वेनाय प्रभरामहे मतिम् यथा नः समसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडाडो रुद्रोदनो मयस्कृधि क्षयद्वेनाय नमसा विधेमते यच्छञ्चयोश्च मनुरागजे पिता तदस्याम तव रुद्र प्रणीतौ बाणो महान्तमुतबाणो अर्भकम् बाण उक्षन्तमुतबाणमुक्षितम् बाणवदे पितरम् मोच मातरम् प्रिया बाणस्तनवो रुद्ररेणः बाणस्तोके तनके बाण आयुषि बाणो गोषु बाणो अस्मेषु रेणः वीरान्बाणो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आराध्ये गोघ्नपुत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिजते वभ्रूह्यथा च नः शर्म गच्छद्युपर्हाः सुहिश्रुतम् गत्तदतम् युवानम् मृगन्न भीममुपहत्रमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेभस्तोकायतनयाय मृडया मेढुष्टम शिवतम शिवो नः सुमना भवा परमे वृक्ष आयुधम् निधाय कृत्यम् वसा न आचरपि नागम् बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशाना भगवः पराचेनामुखाकृधि सहस्राणि सहस्रसो ये रुद्रा अधिभूम्या
तेषागुं सहस्रजो जने बधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाश्रुतिकण्ठा सर्वा अधः क्षवाचराः नीलग्रीवाश्रुतिकण्ठादिवकुम् रुद्रागुपश्रुताः ये वृक्षेषु सस्मिन् च नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखादकपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपतो जनानि ये पथाम् पथिरक्षय ऐलभृताय व्युधः ये तीर्थानि प्रचलन्ति श्रृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयोजने बधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नम् वातो भरिणमिडभस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रतिचेर्दशो दिचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यम् यष्मागश्च नो द्वेष्टितम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वादृकमिव बन्धनान् मृत्योर्मक्षेयमामृता आदे यो रुद्रो अग्नौ यो अप्सृज ओषधेषु यो रुद्रो विश्वा भुवनाविवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हियस्विषु सुधम् वाजो विश्वस्य क्षयति भेषज स्यात् यक्ष्वा महेशो मनसाय रुद्रम् नमो अभ्यग्देवमसुरम् नुमस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजो यगम् शिवाभिमर्शनः एते सहस्रमयुतम् पाशामृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायजा सर्वा नवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा ओन्नम भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानाम् ग्रन्थिरजरुद्रमाविशान्तकाः येनान्येनाप्याघस्वा